नाशिते भदैष्यकं नताशुभाजुनाशकं नमामि तं विनायकं नतेतरातिभीकरं नवोदितार्कभास्वरं नमत्सुरारिनिर्जरं नताधिकापदुद्धरं सुरेश्वरं निधीश्वरं गणेश्वरं गणेश्वरं महेश्वरं तमाश्रये परात्परं निरन्तरं समस्तलोकशङ्करं निरस्तदैत्यकुञ्जरं वरेदरोदरं वरं वरे भवत्रमक्षरं कृपाकरं क्षमाकरं मुदाकरं यशस्करं मनस्करं नमस्कृतं नमस्करोमि भास्वरम् अकिञ्चनातिमासनं दुरन्तनोक्तिभाजनं पुरारिपूर्वनन्दनं सुरारिगर्वचर्वनं प्रपञ्चनाशभीषणं धनञ्जयादिभूषणं तपोलदानवारणं भरे पुराणवारणं नितान्तकान्तिदन्तकान्तिमन्तकान्तकात्मजम् अचिन्त्यरूपमन्तहीनमन्तराय कृन्तनं सुदन्तरे निरन्तरं वसन्तमेव योगिनं तमेकदन्तमेव तं विचिन्तयामि सन्ततं महागणेश पञ्चरत्नमादरेण योन्महं प्रजल्पति प्रभातके हृदिस्मरं गणेश्वरम् अरोगतामदोषतां सुसाहितीं सुभद्रतां समाहितायुरस्त्रभूतिमभ्युमयति सोचिरात् जय गणेश जय गणेश जय गणेश पाहि मां श्रीगणेश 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 रक्ष मां जय गणेश पाहि मां श्रीगणेश रक्ष मां जय गणेश पाहि मां श्रीगणेश रक्ष मां गजानन भगवान की जय। ततः नमस्कार अंदर मातृदेवो भव मातृदेवो भव पितृदेवो भव पितृदेवो भव आचार्य देवो भव आचार्य देवो भव अतिथि देवो भव अतिथि देवो भव सर्वेभ्यो ब्राह्मणेभ्यो महाजनेभ्यो वेदविद्भ्यो नमो नमः। ततः पुण्याः वाचनं कुर्यात्। भूमि की नमस्कार शिवनामृति विभवान् अक्षराणि वेषणे इच्छान शर्मप्रदाः ఈ వస్త్రం ముట్టుకోండి అభివస్త్రాः సుదనాన్యర్షాభిధేనో సుదగాः పూజమానాः అభిచంద్రావర్తవేణో హిరణ్యాభిష్వాः ప్రతినో దేవసోమా ఓషధే బియ్యం ముట్టుకోండి ఓషధయ సంవదంతే సహరాజ్ఞాः యస్మై కరోతి బ్రాహ్మణస్త్వగం రాజన్ పారయామసి आकलशे सुधावते पवित्रे परिशिष्यते उक्तैर्यज्ञेषु वर्धते तन्मे गंगे यमुने सरस्वती चतुर्स्त्वमनो सुधावरिष्या रुद्रध्यार्थस्तयार्जे गीये सुनक्या सुशोमया गोमूत्रं गोमय नित्यपुष्टाङ्गरेशनेम् ईश्वरे गो सर्वभूतानां त्वामयोपः पये श्रियो कलशेषु गन्धं निक्षिप्य याः फलनेर्याफलापुष्पायाश्च पुष्पिणीः बृहस्पति प्रचोदासानो मञ्चवन्तमगुम्मसः यो देवस्सवितास्माकं धियो धर्मादिगोचराः प्रेरयेतस्य यद्वर्गस्तद्वरेण्यमुपास्महे गन्धद्वारान्दुराधर्षान् नित्यपुष्टाङ्गरेशनेम् ईश्वरेणो सर्वभूतानां त्वामयोपः पये श्रियो ॐ अश्वत्थेवो निषदनं वर्णेव वसुधिकृता गोभाडयत् किल सधजत् सनवध पूरुषम् इमं मे वर्णश्रुति अक्षत्र चेतुः पट्कोंडि इमं मे वर्णश्रुति हममध्यानमृडय स्वामवस्य राजगे ॐ भुवस्वः कलशे वरुणमावादि स्थापयामि पूजयामि वास्तोस्पदे प्रतिगाणे यस्मान् स्वावेशो अनमीव भवानः महे प्रतिदन्नादः स्वदन्ने दत्वपदेशं चतुष्पदे भुवस्वः दक्षिणकलशे इन्दुलो वेण्डि दक्षिणकलशे वास्तुपुरुषमावाहयामि ब्रह्मादेवानां स्थापयामि पूजयामि प्राणामहिषा मृगाणां श्रेणागृभ्राणागस्वाय दर्पणानागो सोम पवित्रमत्ये दिरे भण्डो भुवः स्वः ॐ भूर्भुवस्वः उत्तरकलशे ब्रह्माण्डमावाहयामि स्थापयामि पूजयामि वर्णत्रय देवताभ्यो नमः सकलोपचार पूजां परिकल्पयामि लक्ष्मीनारायणाभ्यां नमः उमामहेश्वराभ्यां नमः वाणी हिरण्यगर्भाभ्यां नमः हृदयपुरन्दराभ्यां नमः अरुन्धतीप्रतिष्ठाभ्यां नमः श्रीसीतारामाभ्यां नमः इष्टदेवताभ्यो नमः कुलदेवताभ्यो नमः सर्वेभ्यो ब्राह्मणेभ्यो महाकालीदेवताभ्यो नमः सर्वेभ्यो ब्राह्मणेभ्यो नमो नमः अवनीकृत जानमण्डल कमलमुकुलसदृशमण्डलीं शिरस्यादाय दक्षिणेन पार्णा सुवर्णपूर्णकलशं धारयित्वा तेनाय प्रमाणेन
पुण्यं पुण्याहं दीर्घमायुरस्तु शिरस्य विमन्त्र्य शिवा आपस्सन्तु सन्तु शिवा आपः सौमनस्यमस्तु अप उपस्पृश्य अक्षतञ्जारिष्टञ्जास्तु अर्चुतप्रार्चुतप्रियमेधासु अर्चुत अर्चन्तु पुत्रकार्तुवरण्णदृष्णवत्